पादुकम् चराचरन्तस्थितभूतनायकम् विराजमाननानामदिदेशिकम् वराभयालङ्कृतपनिमाश्रये वारसनस्थं मणिकान्तमुज्ज्वलम् करं भुजोपथविभूतिभूषणम् स्मरायुधकारमूढरविग्रहम् स्मरामि शास्त्रं मनाथरक्षकम् स्मराधिसङ्गीतरसानुवर्धनम् स्वराजकोलाहलदिव्यकीर्तनम् धाराधरेन्द्रोपरि नित्यनर्तनम् किरातमूर्तिं कलये महद्धनम् निरामयानन्दधयापयोनिधिम् परात्परं पावनभक्तसेवाधिम् राधिविजेधनवैद्युताकृतिम् हरेशभाग्यात्मजमाश्रयाम्यहम् हरीन्द्रमातङ्गतुरङ्गमासनम् हरेन्द्रभस्मासनशङ्करात्मकम् किरीटहारङ्गधकङ्कणोज्ज्वलम् पुरातनं भूतपतिं भजाम्यहम् वरप्रधां विश्वावसीकृत्याकृतिम् सुरप्रधानं शबरिगिरीश्वरम् उरुप्रभं कोटिदिवाकरप्रभम् गुरुं भजेऽहं कुलदैवतं सदा आरण्यसाथूलमृगाधिमोदकम् आरण्यवर्णं जडेकनायकम् तरुण्यसमद्निलयं सनातनम् कारुण्यमूर्तिं कलये दिवानीसम् दुरन्ततपत्रयपापमोचकम् निरन्तरानन्दगतिप्रदायकम् परं तापं पाण्ड्यान्यपालबालकम् चिरन्थानां भूतपतिं तमश्रये वरिष्ठमीशं शबरारिगिरीश्वरो वरिष्ठम् इष्टपदम् इष्टदैवतम् अरिष्टदुष्ग्रहं शान्तिधाम् गरिष्ठमष्टपदनेत्रम् आश्रये सरोजशङ्खाधिगाधाविरचितम् करं भुजानेकमहोज्ज्वालायुधम् शिरस्थमूल्यं शिखिपञ्चशेखरम् पुरस्थितं भूतपतिं समाश्रये इति श्री अय्यप्प